ॐ श्री साई ऊदीदारना महाग्रहपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडां हरत्यासुते द्वारकामायि भस्मं। नमस्ते गुरुश्रेष्ठ साईश्वराय। श्रीकरं नित्यं शुभकरं दिव्यं परमं पवित्रं महापापहरं बाबा विभूतिं धारयाम्यहं। परमं पवित्रं बाबा विभूतिं परमं पवित्रं लीला विभूतिं परमार्थ इष्टार्थ मोक्षप्रदातं बाबा विभूतिं इदमाश्रयामि। साई बाबा विभूतिं इदमाश्रयामि।